नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अभिनेत्रीम् आक्रमित व्यवहारे एर्नाकुलं न्यायालयः नटं दिलीप महोदयम् आकस्कारिकत्व अपराधपत्रात् निरकासयत्। अस्मिन् व्यवहारे प्रथमतः 6 पर्यन्तम् आकस्कारिणः अपराधिनः भवन्ति। तेषां कृते च समर्पित अपराधाः प्रधान प्राट् विभाग हनी एम वर्गीस विधिन्याये प्रास्थौत्। दण्डविधिश्च 26 वर्षे जनवरी मासस्य 12 दिने प्रख्यापयेत्। 8 आगस्कारिस्थाने कल्पितः दिलीप महोदयः निरपराधीति न्यायालयः निर्णयं करोति स्म। स्वम् आकस्कारिणं कर्तुं गूढालोचनां कृत्वा स्वस्य अभिनयजीवितं नाशयितुं यत्नः अकरोत् इति दिलीपः अवदत्। न्यायाधीशायाः विधिं विरुद्ध्य आवेदनं समर्पयेत् इति नियममन्त्री श्री पी राजीव प्रस्तौति स्म। कर्णाटकराज्ये वर्गीयता निरोद्धुं वर्गीयविरुद्धसेना रूपीकृत्य कर्णाटक सर्वकारः। अस्य प्रख्यापनं च रक्षिपुरुषमन्त्री जी परमेश्वर महोदयः कृतवान् आसीत्। दक्षिणकन्नड उडुपी शिमोगा जिल्लाः केन्द्रीकृत्य एव रक्षिपुरुषसेनायाः प्रवर्तनम्। एतदर्थं मावोवादीन् प्रतिरोद्धुं रूपीकृतस्य नक्सल् विरुद्धसेनानाम् अर्धसंख्यासैनिकान् वर्गीयविरुद्धसेनायां नियुक्तवन्तः। प्रथमतया एतासु जिल्लासु केन्द्रीकृत्य भाविनि इतरासु जिल्लासु अपि तेषां प्रवर्तनं व्यापीकर्तुं निश्चिनोति च। 48 सेनाङ्गाः एव अधुना सेनायाः संख्याबलं। DIG DYSP उप कमांडो संघाः अपि सेनाविभागे आगच्छन्ति। धन्यवादः।